श्री विसाई नमः ॐ नमः परं स स्वांति चरण कमल चिन्नकरंदायै भक्तजना मानसनिवासायै श्रीमद रामचन्द्राय भगवतपाद माश्यातम मालोच्याति प्रयत्नतै प्राये प्रत्यक्षरम कुर्वी गीता गुडार्थ दीपिकाम्

JANAMITI miti kanda trayam krama tadru pasta dasatya gita kanda trayatika ekmi -e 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 keena satkena kanda matro karma karma nista jana niste kathite prthuman tayo इतं समुच्चयो नास्ति अयो रतिविधि विरोध भगवत् भक्तिनिष्टा तु मद्यमी परकीर्तिता उभयानुगता सहायि सर्वविघ्नापनोदिनीपनोदिनी सर्वमिष्टा च सुद्धा च ज्ञानमिष्टा तत्रम तो उप्रसमे कांडे कर्मम पक्त्या कामम पत्यागः वात्मना वात्मना तो उम् पदार्थो विशुद्धात्मा सोपो पति निरूप्यते द्वितीये भगवत भक्ति निष्ठा वर्णना वात्मना भगवान् परमानन्दस्तत्पादार्थ पदार्थयेति तृतीये तु, तु तयोरज्ञे वाक्ये वाक्यार्थो वर्णते स्फुटम् एवम् अप्येत्रम् काण्डानाम् सम्बोधोऽस्ति परस्परम् प्रत्यय विशेषस्तु तत्र तत्रैव वच्यते धनपर्वेदम् शास्त्रार्थ तेन कथ्यते निष्कामकर्मानुष्ठानम् त्यागात् काम्यानि सिद्धयौ तत्रापि परमो धर्मो तपस्तुत्यादीकम् मरे क्षीणपापस्य चित्तस्य विवेके योग्यताया यदा इक्यता यदा नित्या नित्यविवेकस्तु जायते जायती शुगृड़ अस्तर या मत्रार्थ बैराज्यं बसी कारा विदं क्रमात। ततं समाधि संपत्यं सन्यासु निष्ट तुभवि इवं सर्व परित्यागा ममोच्चा गुरुपा, गुरुपा, मुपदेश ततं सन्देहा संदिया, सन्देहानाय वेदान्तश्रवणादिकम् सर्वमुत्तरमीमांसहस्रा मतोपयुज्यते ततस्तत्परिपाकेण निदि निष्चता योगशास्त्रम् യോഗം ക്ഷീണദോഷി താകോമതിർത് സാക്ഷാ കൂർണമുക്ഷം ക്ഷീണ ദോഷീ തേ വാക്യമതിർ ഭ

गामिनी जायन्ते तत् ज्ञानप्रभावति प्रारब्धकर्म विच्छेपाद्वासना चेपाद्व तु नश्यन्ति सा सर्वतो बलवत्तां समे मेनोपसाम्यति समीमो समिमो धारणादानं समाधिरिति यान्त्रिकम् यमादि पञ्चकम् पूर्वम् तदर्थम् अपयुज्यते सूरप्रणिधानात् समाधिसिति कृतम् ततोऽभिन्मनो नाशो वासनास्येव च तत्तु ज्ञानं मनोनाशो वासनाशेत्यपि യുഗം പത്രീതയാസീവൻമുഗ്ധീ ദൃാഭി സമേത ശ്രോതൗത്യേവാം സംത്നം സാധനം ചേട്ടി പുരാ സികൾപമാധി निर्विकल्प समाधिस्तु भवेत् तत्रं भेत्रे भूमिग पित्युष्टते सूत्रत्वादि ये परबोधितः भते पित्युष्टते नैवम सदा भवति तन्मया एवम् भूतो ब्राह्मणं चाद्वारिस्तु प्रवादिनं गुणातीतः

एवम् प्रामि सिद्धावाप्युत्तरोत्तरभूमये विधेया भगवत् भक्तिस्ताम् विनाशाति जीवन्मुक्तिदशायाम् तु न भक्ते फलकल्पना अध्येष्टम् त्वा देव स्वभावो भजनम् मरे

मनोत्साहतिकामकर्मानुष्ठानमूलम् मोक्षे कीर्तितम् शोकातीरासुरु पापाम् तस्य च प्रतिबन्ध यत् सुधर्म विभ्रंशम् प्रति सेवनम् से फलापि सन्ति सहंकार क्रिया आविष्टम पुरुषो नित्यमे नित्यमे वमासुर पापां बे उमार्थ लाभ युक्तिसन भवति दुःखसंततिम् दुःखम् स्वावो तो देशम् सवसाम् प्राणिनामिय अतस्तत् साधनम् त्याज्यम् सुगमो आदिकम् सदा

सुकमारदी सर्वासुरपा निवृत्ता पाएपदेशन सुधर्माष्ठा पुरषाथ प्राप्यता मीटे भगवदपदेशन संवाद साख्यायिका विद्यास्तुत्यर्थम जनक यज्ञ जनक यज्ञे बलक संबाधादि संबाधादि ददू परिसत्सु तथा प्रसिद्ध महानुभावोप्यो अर्जुनो राजा गुरु पुत्र मित्र हमेशम सु अमेशम प्रत्यय निमित्त स्निहा निमित्त मितस्यम सुखमोहस्यमाभि भूता विवेका भूता विवेका विज्ञाना आशोत्येवम् चित्रधर्मी युद्धे प्रवृत्तो भी तस्माभिद्यादु परानम् विद्यादु परानम् परधर्मं च विचाजीवनादि चित्रियं प्रति प्रति सिद्धम् प्रतीम् कर्तुः प्रभकृते तथा च मेन अर्थे मग्नोभूतम् भगवदुपदेशसा उपदेशात्े माम् विद्याम् लब्धाम् आपवनीयम् पुनम् सधर्मी प्रभृति कृतकृत्यो वेदी

ദർശതൗ അർജന യുദ്ധാഖ്യേ സധർമ്മീ വിനീകം പ്രവീതിരിയാദീന പരസൈന്യം ചേട്ടം മുക്തം തോത കാഷ്ട പ്രശ്നം सञ्जयम् प्रति धर्म जेत्र इत्यादिनाम् श्लोकेन तत्र धृतराष्ट्राववाचेति सम्पायन वाक्यम् जनमे जयम् प्रति पाण्डवानाम् जयकारणम् पूर्वमार्कण्ड्य स्वपुत्रराज्यम् ब्रह्शाद्भीतो धृतराष्ट्रम् प्रपच्ये सुपुत्र जय कारणम आसनम पूर्वम यूषहो सवो योस्मी सवोपी संतम कुरु चत्रे सोवेता संगतम मामका मदीयम दुर्योधना दयौ पांडवाशय निश्चिरादय कृपुरवतम किं कृतवन्तं किं पूर्वोभूतयो सानुसारिनम യുദ്ധമേന ചിന്തിവൃത്തേസ്മാർജുനദി വീരപുരുഷനിവൃത്തി श्री स्टारपणमस्तु